ॐ अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णारजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमज्ञां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमां देवीं जुखतां कांसोऽस्मितां हिरण्यप्रकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपावये श्रियं चन्द्राप्रभातां यथजा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां तां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्या फलानि तपसानुदन्तु या अन्तरायाश्च वैया अलक्ष्मीः उपैतुमा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे। क्षुप्तिपासां मलाज्येष्टाम् अलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्निर्गुणमे गृहात् गन्धद्वारां दुराधर्षां निष्टपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु चिह्नानि चिक्लीतावच मे गृहे निचा देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो द्वास्योऽश्वानविन्देयं पुरुषानहं यः शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। पद्मानने पद्मविपत्रपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधस्व। पद्मानने पद्मौरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने धनं मे जुखतां देवी सर्वकामाश्च देहि मे। पुत्रपौत्राधनं धान्यं हस्तश्वाश्वातरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायु धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विना वैनतेय सुमं पिब सोमं पिबतु वृत्तः। सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसूक्तजापिनां। सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं। विष्णुपत्नीं क्षमां देवीं। माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभाम्। महालक्ष्मी च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दः कर्दमा श्रीदा चिक्लीत इति विश्रुतः। ऋषयः स्त्रियपुत्राश्च श्रीदेवी देवता मतः। ऋणरोगादिदारिद्र्य पापाच्युतपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रीवर्चस्वमायुष्यमारोग्यमाभिधाच्छोभमानं महीयते। धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ हिरण्यवर्णां हरिणीं सुवर्णारजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमज्ञां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमां देवीं जुखतां कांसोऽस्मितां हिरण्यप्रकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपावये श्रियं। चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः। तस्या फलानि तपसानुदन्तु या अन्तरायाश्च वै या अलक्ष्मीः। उपैतुमा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे। क्षुप्तिपासां मलाज्येष्टाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वान्निर्गुणमे गृहात्। गन्धद्वारां दुराधर्षां निष्टपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं। मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिह्नानि चिक्लीतावच मे गृहे। निचा देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो द्वास्योऽश्वानविन्देयं पुरुषानहं। यः शुचि प्रयतो भूत्वा जुहुयादाज्यमनवहं। सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। पद्मानने पद्मविपत्रपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधस्व। पद्माननी पद्मौरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने धनं मे जुखतां देवी सर्वकामाश्च देहि मे। पुत्रपौत्राधनं धान्यं हस्तश्वाश्वातरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायु धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विना वैनतेया सुमं पिब सोमं पिबतु वृत्तः। सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसूक्तजापिनां। सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दः कर्दमा श्रीदा चिक्लीत इति विश्रुतः। ऋषयः स्त्रियपुत्राश्च श्रीदेवी देवता मतः। ऋणरोगादिदारिद्र्य पापाच्युतपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रीवर्चस्वमायुष्यमारोग्य माभिदाक्षोभमानं महीयते। धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ हिरण्यवर्णां हरिणीं सुवर्णारजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमज्ञां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमां देवीं जुखतां। कांसोऽस्मितां हिरण्यप्रकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपावये श्रियं। चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः। तस्या फलानि तपसानुदन्तु या अन्तरायाश्च वै या अलक्ष्मीः। उपैतुमा देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे। क्षुप्तिपासां मलाज्येष्टाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वान्निर्गुणमे गृहात्। गन्धद्वारां दुराधर्षां निष्टपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं। मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिह्नानि चिक्लीतावच मे गृहे। निचा देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो द्वास्योऽश्वानविन्देयं पुरुषानहं। यः शुचि प्रयतो भूत्वा जुहुयादाज्यमनवहं। सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। पद्मानने पद्मविपत्रपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधस्व। पद्मानने पद्मौरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने धनं मे जुखतां देवी सर्वकामाश्च देहि मे। पुत्रपौत्राधनं धान्यं हस्तश्वाश्वतरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायु धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विना वैनतेय सुमं पिब सोमं पिबतु वृत्तः। सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसूक्तजापिनां। सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दः कर्दमा श्रीदा चिक्लीत इति विश्रुतः। ऋषयः स्त्रियपुत्राश्च श्रीदेवी देवता मतः। ऋणरोगादिदारिद्र्य पापाच्युतपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रीवर्चस्वमायुष्यमारोग्य माभिदाक्षोभमानं महीयते। धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ हिरण्यवर्णां हरिणीं सुवर्णारजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमज्ञां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमां देवीं जुखतां कांसोऽस्मितां हिरण्यप्रकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपावये श्रियं। चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु या अन्तरायाश्च वै या अलक्ष्मीः। उपैतुमा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे। क्षुप्तिपासां मलाज्येष्टाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वान् गुणमे गृहात्। गन्धद्वारां दुराधर्षां निष्टपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं। मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिह्नानि चिक्लीतावच मे गृहे। निचा देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं। पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह। आद्रां यः कर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो द्वाशोऽश्वानविन्देयं पुरुषानहं यः शुचि प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। पद्मानने पद्मविपत्रपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधस्व। पद्मानने पद्मौरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने धनं मे जुखतां देवी सर्वकामाश्च देहि मे। पुत्रपौत्राधनं धान्यं हस्तश्वाश्वतरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायु धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विना वैनतेय सुमं पिब सोमं पिबतु वृत्तः। सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसूक्तजापिनां। सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दः कर्दमा श्रीदा चिक्लीत इति विश्रुतः। ऋषयः स्त्रियपुत्राश्च श्रीदेवी देवता मतः। ऋणरोगादिदारिद्र्य पापच्युतपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रीवर्चस्वमायुष्यमारोग्य माभिदाक्षोभमानं महीयते। धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ हिरण्यवर्णां हरिणीं सुवर्णारजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमज्ञां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमां देवीं जुखतां कांसोऽस्मितां हिरण्यप्रकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपावये श्रियं। चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु या अन्तरायाश्च वैया अलक्ष्मीः। उपैतुमा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे। क्षुप्तिपासामलाज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वान् गुणमे गृहात्। गन्धद्वारां दुराधर्षां निष्टपुष्टां करीषिणीं। ईश्वरीं सर्वभूतानां तामिहोपवये श्रियम्। मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमा। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिह्नानि चिक्लीतावच मे गृहे। निचा देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो द्वास्योऽश्वानविन्देयं पुरुषानहं। यः शुचि प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। पद्मानने पद्मविपत्रपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधस्व। पद्मानने पद्मौरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने धनं मे जुखतां देवी सर्वकामाश्च देहि मे। पुत्रपौत्राधनं धान्यं हस्तश्वाश्वतरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायु धनं सूर्यो धनं वसुः धनमिन्दो बृहस्पतिर्वरुणो धनमश्विना। वैनतेय सुमं पिब सोमं पिबतु वृत्तः। सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसूक्तजापिनां। सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दः कर्दमा श्रीदा चिक्लीत इति विश्रुतः। ऋषयः श्रियपुत्राश्च श्रीदेवी देवता मतः। ऋणरोगादिदारिद्र्य पापच्छुदपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रीवर्चस्वमायुष्यमारोग्य माभिदाक्षोभमानं महीयते। धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ हिरण्यवर्णां हरिणीं सुवर्णारजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमज्ञां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमां देवीं जुखतां। कांसोऽस्मितां हिरण्यप्रकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपावये श्रियं। चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्या फलानि तपसानुदन्तु या अन्तरायाश्च वैया अलक्ष्मीः। उपैतुमादिवसकः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमेद्यं ददातु मे। क्षुप्तिपासामलाज्येष्टाम् अलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्निर्गुणमे गृहात्। गन्धद्वारां दुराधर्षां निष्टपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं। मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु चिह्नानि चिक्लीतावच मे गृहे निचा देवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह। आद्रां यः करिणीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो द्वास्योऽश्वानविन्देयं पुरुषानहं। यः सूची प्रयतो भूत्वा जुहुयादाज्यमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। पद्मानने पद्मविपत्रपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधस्व। पद्मानने पद्मौरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायी गोदायी धनदायी महाधने धनं मे जुखतां देवी सर्वकामाश्च देहि मे। पुत्रपौत्राधनं धान्यं हस्तश्वाश्वातरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनमग्निर्धनं वायु धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विना। वैनतेय सुमं पिब सोमं पिबतु वृत्तः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्त्या श्रीसूक्तजापिनां। सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दः कर्दमा श्रीदा चिक्लीता इति विश्रुतः ऋषयः श्रियपुत्राश्च श्रीदेवी देवता मतः। ऋणरोगादिदारिद्र्य पापाच्युतपमृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रीवर्चस्वमायुष्यमारोग्य माभिदाक्षोभमानं महीयते। धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। इति ऋग्वेदोक्तं श्रीसूक्तं सम्पूर्णम्।